नमः सर्वेभ्यः। श्रूयते किल? आं महोदय, श्रूयते। अस्तु। गतकक्षायां वयं सर्वेपि येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति इत्यस्मिन् विषये चिन्तनं कृतवन्तः इति मन्ये। सत्यम्। अत्र कस्यापि वा सन्देहः नास्ति इति विचिन्त्य अग्रे गन्तुमिच्छामि। यदि यस्य कस्यापि वा अस्ति चेत् कृपया सूचयन्तु, नास्ति चेत् साक्षात् अग्रिमं श्लोकं प्रविशामः। नास्ति इति विचिन्त्य अग्रे गच्छामः। श्लोकमेकवारं वदामि। वरं पर्वतदुर्गेषु भ्रान्तं वनचरैः सह। क्षम्यतां महोदय, वयं न दृश्यते। पाण्डुरङ्ग महोदय दृश्यते। भवान् तत्र प्रेजेंटेशन् इति नागराज महोदयस्य प्रेजेंटेशन् ब्राकेट् मध्ये भवति, तत् क्लिक् करोतु। अस्तु अस्तु अस्तु। वरं पर्वतदुर्गेषु भ्रान्तं वनचरैः सह न मूर्खजनसम्पर्कः सुरेन्द्रभवनेष्वपि। अत्र किञ्चित् आदौ शब्दानां विभजनं प्रथमं कुर्मः। तन्मध्ये यद्यद् दृश्यते तद् केचन अंशाः एवमेव साक्षात् उच्यन्ते, अन्ये केचन विचाराः तस्य परिचयं दत्वा कदाचित् अग्रे वक्तुम् इष्ट्वा पाठे अग्रे गम्यते। अत्र शब्दानां विभाजनम् एवं भवति। वरं पर्वतदुर्गेषु, वयमत्र किञ्चित् प्रयत्नं कुर्मः अवगन्तुं। पर्वत इति शब्दः यः वर्तते तेन साकं दुर्गः इत्यपि अपरः शब्दः तत्र अन्तर्गतः अस्ति। गतकक्ष्यायां मया उक्तमस्ति इति मन्ये यत् अक्षरयोः वर्णयोः वा संयोगः सन्धिः भवति, शब्दयोः पदयोः वा संयोगः समासः भवति इति। कदाचित् समासे अक्षराणां संयोगरूपेण सन्धिरपि भवितुमर्हति, परन्तु सन्धौ समासः कदापि न भवितुमर्हति। अत्र पश्यामः, पर्वत दुर्ग इति शब्दद्वयं वर्तते, परन्तु तयोः अविनाभावत्वेन इव संलग्नौ स्तः। तयोः संलग्नः दृश्यते। अत्र विद्यते कश्चन समासः। कथं तस्य समसनम् इत्युक्ते तस्य सम्यक्तया अवगमनं कथम् इत्यत्र वयं पर्वतः इति शब्दस्य अर्थं जानीमः, दुर्गः इत्यस्यापि शब्दं जानीमः। दुर्गः इत्यत्र शब्द अर्थद्वयम्। एकस्तु वयं चित्रदुर्गः इति चित्रदुर्गस्य नाम श्रुतवन्तः इति मन्ये। तत्र बृहदेकं निर्मितवन्तः दुर्गं। द्वितीयं नाम दुर्ग इत्युक्ते दुर्गम, गन्तुं दुष्करम् इत्यस्मिन् दुर्गमः इति भवति तत्। अत्र पर्वतदुर्गेषु इत्यत्र पर्वतस्य दुर्गेषु इत्यस्मिन् अर्थे प्रदेशविशेषः वर्तते अत्र। अतः समासविषये एवं शब्दाः दृश्यन्ते, प्रथमं। द्वितीयं नाम अग्रिमः विचारः नाम भ्रान्तं। वरं भ्रान्तं इति शब्दः अस्ति। वनचरैः, अत्रापि पुनः वन इत्यपि अस्ति शब्दः, चरः इत्यपि शब्दः अस्ति। चरति इति चरः। अतः अत्रापि पुनः कश्चन समासः वर्तते। सः इति शब्दं वयं जानीमः।
बहूनां कृते स तथा हकारः यारालाव श श स ह इत्यस्य विसर्गेण साकं विपर्ययः भवति, कन्फ्यूजन् भवति। तथा न करणीयः। अग्रे कदाचित् वदामः। न इति शब्दः अस्ति। न इति शब्दस्य विशेषो नाम अयम् अभावार्थकः अस्ति। न अस्ति इत्युक्ते अर्थः नास्ति इति वयं जानीमः। बुद्धिः नास्ति इत्युक्ते बुद्धेः अभावः। सामान्यार्थे वयम् एवं ज्ञातुं शक्नुमः। तर्हि पुनः कश्चन अन्यः शब्दः अस्ति वा इत्युक्ते मा इत्यपि शब्दः अस्ति। मा इति शब्दः संस्कृतभाषायां निषेधार्थकः। मा कुरु धन जन यौवन गर्वम् इति शङ्कराचार्याणां वचनं। तथैव मा भैषीः, मा भवेत्, मा भवतु, मा अभूत् पर्यावरणप्रदूषणम् इत्यत्र मा इत्युक्ते निषेधार्थकः। निषेधः नाम प्रिवेन्शन् अथवा प्रोहिबिशन्। न इत्युक्ते यत्र नास्ति, नास्ति इत्यत्र लेस् इति आङ्ग्लभाषायां भवति, अथवा ये इति अथवा अन् इत्यस्मिन् अर्थे भवति सामान्यतः। न तथा मा इत्यनयोः व्यत्यासं वयं ज्ञातुं प्रयत्नं कुर्मः। अग्रिमः मूर्खजनसम्पर्कः इति तत्र शब्दद्वयं विहितमस्ति। शब्दत्रयं तावत् मूर्खः इति शब्दः, जनः इति अपरः शब्दः, सम्पर्कः इति पुनः तृतीयः शब्दः तत्र योजितः अस्ति। पुनः अग्रे गच्छामश्चेत् सुरेन्द्रभवनेषु अपि इत्यत्र सुर इन्द्र भवनेषु इति शब्दत्रयं वा शब्दचतुष्टयं वा द्रष्टुं शक्यते। शब्दत्रयं तावत्। एवं एते सर्वेपि विचाराः अस्माकं मनसि समासस्य बीजं वपेयुः। अग्रे कदाचित् यदा यदा सम्भवति तदा तदा एतेषां शब्दानाम् एतेषां व्याकरणांशान् पठितुं प्रयत्नं कुर्मः, पठनं कर्तुं प्रयत्नं कुर्मः। इदानीं श्लोकः बहु सुलभः अस्ति अवगन्तुं। वनचरैः सह पर्वतदुर्गेषु भ्रान्तं वरम्। वनचरैः नाम ये वनचराः भवन्ति, अरण्यवासिनः भवन्ति, तैः साकं, तैः इत्युक्ते पुनः तृतीया विभक्तिः। अत्र कश्चन व्याकरणविशेषः। अत्र सः इति शब्दस्य प्रयोगे सः इति शब्दः कन्नडभाषायां वोडने जोतेगे इत्यस्मिन् अर्थे भवति। आङ्ग्लभाषायां वित् इत्यस्मिन् अर्थे प्रयोगः भवति। यदा एतस्य शब्दस्य एतदव्ययमस्ति, एतस्य अव्ययस्य प्रयोगः भवति, तदा तत्सम्बन्धि नामपदं सर्वदा तृतीया विभक्तौ एव भवेत्। सः युङ्क्ते अप्रधाने इति सूत्रम्। कुतः इति किञ्चित् चिन्तयन्तु। नाम सामान्यतः कन्नडभाषायां किं कुर्मः, ಅವನ ಜೊತೆಗೆ ಇವನು ಇದ್ದನು, ಅವನ ಜೊತೆಗೆ इति कथयामः। परन्तु संस्कृतभाषायाम् ಅವನಿಂದ ಜೊತೆಗೆ ಇವನು ಇದ್ದಾನೆ इति तत्र उल्लेखः भवति इति अर्थः भवति। कथं भवति ಅವನ ಜೊತೆಗೆ इत्येव युक्तं किल इति कन्नडभाषिकजनानां तद् किञ्चित् लघूकृत्वा वक्तव्यं चेत् केडिजनानाम् इति। केडि इत्युक्ते कन्नडधीराः ते। कन्नडधीराणां मनसि प्रायः एवं भवेत्। अदेङ्गाग्बिडुत्ति तृतीया विभक्ति कथं भवति, तृतीया विभक्तिः तत्र इति भवेत्। किञ्चित् चिन्तयन्तु। नाम षष्ठी विभक्तिः इति या वर्तते तस्य क्रियया साकं कोऽपि सम्बन्धः नास्ति। मया पूर्वम् उक्तं रामपुत्रः देवालयं गच्छति इत्यत्र कः देवालयं गच्छति इत्युक्ते पुत्रः देवालयं गच्छति। कस्य पुत्रः इति प्रश्नः उद्भवति चेत् रामस्य पुत्रः इति भवति।
यद् क्रियान्वयी तत् कारकम् इति सूत्रं तु दृश्यते एव अस्माभिः यत् क्रियासम्बन्धं वर्तते तत् कारकम् इति सामान्यतः वयं वदामः कारकप्रयोगाः तथैव तिष्ठन्ति परन्तु अत्र पश्यामश्चेत् तत् क्रियासम्बद्धमेव नास्ति किल इत्युक्ते अतः एव संस्कृतभाषायां सम्यक्तया उक्तमस्ति किञ्चिदिव आङ्ग्लभाषायां चिन्तनं कुर्मश्चेत् आङ्ग्लभाषायां तृतीयाविभक्तेः इन्स्ट्रुमेण्टल् केस् इति कथयामः करणकारकं केन क्रियते इत्युक्ते तत्र कर्ता कोऽपि अस्ति सः किमपि कारयति माडिसुत्ताने यः कोऽपि वा मया साकं भवति चेत् कन्नडभाषायां नन्न जोतेगे इरुत्ताने इति कथयामश्चेत् तस्य स्थानार्थम् ಅವನು ಇರುವುದಕ್ಕೆ ಕಹ ಕಾರಣಂ ಅಥವಾ ಕಿಂ ಕಾರಣಂ ನಾಮ ಅಹಮೇವ तर्हि अहम् इन्स्ट्रुमेण्टल् अभवं किल तस्य कृते अतः सः वर्तते सः अस्ति कन्नडभाषायां यथा वदामः कस्य सः अस्ति इति न भवति केन सः अस्ति केन कारणेन इत्यस्मिन् अर्थे केन जनेन सह अस्ति इति तत्र व्याख्यानं तत्र चिन्तनम् अतः सामान्यतः यत्र यत्र सः इति भवति तत्र शीघ्रतया तृतीयाविभक्तिं पश्यन्तु तत् साकं सङ्गच्छते वा इति किञ्चित् पश्यन्ति चेत् सुखं भवति ज्ञातं भवति अत्र पुनः श्लोकं पश्यामश्चेत् वरं वनचरैः सह पर्वतदुर्गेषु भ्रान्तं नाम भ्रमणम् इत्यर्थः ये अरण्यवासिनः भवन्ति वने अरण्ये तैः साकं पर्वतस्य अत्यन्तदुर्गमक्षेत्रेषु भ्रान्तं भ्रमणं वरं योग्यं शिष्टं चिन्ता नास्ति समस्या नास्ति तत्र न भोः भवान् कदापि नागतवान् अस्ति इति मन्ये नागरहोळे मध्ये आगच्छतु अथवा बण्डीपुरं वा आगच्छतु भवान् बेङ्गळूरीयः मैसूरुनगरस्य मैसूरुजिल्लायाः चामराजनगरजिल्लायाः कथं जानाति भवान् इति भवन्तः वदन्ति चेत् अत्र कविरेव तस्य उत्तरं ददाति किमिति हिमालयस्य ट्रेक्किङ्ग् वा गन्तुं शक्यते सुलभरूपेण यदत्यन्तं सुकरं नास्ति यदत्यन्तं दुर्गममेव अस्ति तत्र भ्रमणं युक्तं वरं श्रेष्ठं परन्तु मूर्खजनस्य सम्पर्कः मूर्खजनैः सह सम्पर्कः मूर्खजनानां मध्ये जीवनं तत्सर्वं सुरेन्द्रभवनेष्वपि न युक्तं न वरं सुरेन्द्रभवनं नाम सुरेन्द्रः नाम महेन्द्रः महेन्द्रो नाम अद्यतन इन्द्रः इन्द्रभवनं नाम तत्र स्वर्गः एव तस्य अमरावती यद् वर्तते आन्ध्रप्रदेशस्य न अत्र तत्र अमरावती या वर्तते तस्यां यदि अस्माकं जीवनं भवति भवान् मूर्खेन साकं तिष्ठतु इति वदति चेत् मास्तु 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 अहम् अरण्ये गत्वा तस्मिन् दुर्गमक्षेत्रेषु चरित्वा कथञ्चित् वनचरैः साकं वा भविष्यामि मूर्खजनैः साकं तत्र भवितव्यं चेत् कदापि न शक्यते इत्यत्र मूर्खजनैः साकं जीवनम् अत्यन्तं कष्टम् तर्हि मूर्खः इति कुतः तं वदामः इत्युक्ते यः सामान्यमपि विषयं न अवगच्छति यः परिपूर्णतया चिन्तयितुं न शक्नोति मया पूर्वमुक्तं किञ्चन काचित् आङ्ग्लगाथा अहं स्पष्टं स्मरामि He who knows not and knows not, he knows not, he is a fool, shun him. सः तद् अयुक्तमिति न जानाति च न अवगच्छति च न स्वस्य उत्क्रमणं करोति च तादृशैः साकम् इन्द्रभवनेष्वपि जीवनं मास्तु इत्येव कथयति अत्र कविः अस्य विवरणम् अत्र पर्याप्तमिति मन्ये एतदवगतमिति मन्ये अत्र न कस्यापि संशीतिः इत्यपि चिन्तयामि यद्यस्ति चेत् कृपया पृच्छन्तु नो चेत् अहम् अग्रे गच्छामि नास्ति इति मत्वा
नास्ति इति भावयित्वा महोदय पृच्छतु महोदय। एकं रिक्वेस्ट् इंग्लिश् आङ्ग्ल गादे अस्ति खलु कृपया प्रेषयतु महोदय बहु सम्यक् अस्ति। अहं तद् ग्रूप् मध्ये प्रेषयिष्यामि, चिन्ता मास्तु, गणे प्रेषयिष्यामि, अस्तु वा? धन्यवादः। अस्तु, न कस्यापि संशयः अत्र इति मत्वा अग्रिमं श्लोकं प्रविशामि। श्लोकः बहु दीर्घः अस्ति, परन्तु अत्यन्तं योग्यमस्ति। चिन्तयामः। शास्त्रोपस्कृतशब्दसुन्दरगिरः, तत्र गिरिः इत्यस्ति, तद् गिरः इति भवेत्। एकं क्षणम् अहमेव परिवर्तयामि। शास्त्रे तद् एनेबल एडिटिंग कृतवान् वा महोदय? नास्ति नास्ति, क्षम्यतां, विस्मृतवान्। अस्तु, वयं जानीमः अत्र किञ्चिदिव समस्या नास्ति। तत्र शास्त्रोपस्कृतशब्दसुन्दरगिरः, शास्त्रोपस्कृतशब्दसुन्दरगिरः शिष्यप्रदेयागमा शिष्यप्रदेयागमा विख्याताः कवयो वसन्ति विषये, विख्याताः कवयो वसन्ति विषये यस्य प्रभोः निर्धनः, यस्य प्रभोः, तत्र पुनः निर्धनाः इति भवेत्। अग्रिमः तज्जाड्यं तज्जाड्यं वसुधाधिपस्य कवयः तु अर्थं विनापि ईश्वराः। तज्जाड्यं वसुधाधिपस्य कवयः तु अर्थं विनापि ईश्वराः। कुत्स्याः स्युः कुपरीक्षकाः किं मणयः यैः अर्घतः पातिताः, यैरर्घतः पातिताः इति अत्र श्लोकः। अत्र शब्दानां प्रत्येकस्यापि शब्दस्य विभागं कृत्वा गच्छामः। तत्र यदि सन्धिः भवति चेत् यः कोऽपि वा म्यूट् अन्म्यूट् कृत्वा एकः कश्चित् वा तत्र एतस्य प्रत्येकस्यापि सन्धिं प्रथमं वदामः, अस्तु वा? गणेश महोदयः वदति चेत् वरं, यः कः भवतु इति स एव भवति चेदपि चिन्ता नास्ति। प्रथमः शब्दः शास्त्रोपस्कृतशब्दसुन्दरगिरः इति शब्दः अस्ति। अत्र कोऽपि सन्धिरस्ति वा महोदय? आम्, शास्त्रः उपस्कृत, शास्त्रोपस्कृत गुणसन्धिः भवति। आम्, शास्त्रः इति भवति वा शास्त्र इति भवति वा? तत्र शास्त्र इति भवति। शास्त्र उपस्कृत इति शब्दः, इति शब्दयोः तद् गुणसन्धिरस्ति इति कारणेन शास्त्रोपस्कृत इत्यस्ति, सत्यम्। अस्तु, अग्रिमः भागः शिष्यप्रदेयागमा इति वर्तते। अत्र कोऽपि सन्धिरस्ति वा? तत्र शिष्यप्रदेय आगमा सवर्णदीर्घसन्धिः भवति। सम्यक् सम्यक्। अग्रिमः भागः विख्याताः कवयः वसन्ति विषये यस्य प्रभोः निर्धनाः। तत्रापि पुनः बहुवचनं भवेत्। तज्जाड्यं वसुधाधिपस्य, अत्र कोऽपि सन्धिरस्ति वा? वसुधाधिपस्य इत्यत्र एक एव। शैलजा भगिनी वदतु, सा प्रथमं नुदितवती। शैलजा भगिनी वदति।
वसुधा अधिपस्य सवर्णदीर्घः वसुधा अधिपः इति वसुधाधिपः तस्य वसुधाधिपस्य इति भवति। इदानीं किक्केरि वीरनारायणमहोदयाः ह्यर्थम् इति शब्दः अस्ति, तत्र कोऽपि सन्धिरस्ति वा? वीरनारायणमहोदयः वक्तुमर्हति, नो चेत् भाग्यश्री भगिनी वदति। त्यक्ता प्लस् अत्याः तत्र ह्यर्थम् इत्यस्ति किल, तत्र सन्धिरस्ति वा नास्ति वा? ह्यर्थम् एतद् अयं शब्दः, ओ यत् तत्र सन्धिरस्ति वा नास्ति वा? नास्ति। अस्तु, त्यजामः। भाग्यश्री भगिनी अस्ति वा, सन्धिरस्ति वा तत्र? यः अर्थम् अर्थे ह्यः अर्थः चेत् ह्यार्थम् इति भवेत् किल, सवर्णदीर्घसन्धिः। चिन्ता मास्तु, अन्या वा काचित्? हि अर्थम् इति शैलजा भगिनी पुनः। हि हि अर्थं, सम्यक्। हि अर्थम् इति तत्र इकारस्य अकारः परः अस्ति, तत्र अकारः परः अस्ति इति कारणे ह्यर्थम् इति भवति तत्। तत्र यण्सन्धेः प्रयोगः अयम्। अग्रिमः अन्यः कोऽपि वा पुनः अन्युत् कृत्वा वक्तुमर्हति। विनापीश्वराः इत्यत्र सन्धौ सन्धि वा सन्ति वा, सन्धौ स्तः वा उत केवलम् एवमेव सन्धिः वा अस्ति वा किम्? वीरनारायणमहोदय। विनाप प्लस् ईश्वरः, विनापेश्वर इति भवति तर्हि अकारस्य इकारस्य विनाप प्लस् ईश्वरः तदेव विनाप ईश्वर इति चेत् विनापेश्वर इति भवितुमर्हति। विनापीश्वर इत्यस्य अत्र विनापि प्लस् ईश्वराः, विनापि ईश्वराः इति भवत्या उक्तं, भगिन्या उक्तं। आम्। अन्यः सन्धिरस्ति इति मम चिन्तनं। सर विना प्लस अपि, विनापि विना अपि इति शब्दद्वयोः तत्र पुनः संयोगः अस्ति। विना अपि ईश्वराः, तत्र सन्धिद्वयमस्ति तत्र। अग्रिमः कुत्स्याः स्युः कुपरीक्षकाः न मणयः यैः अर्घतः पातितः इत्यत्र अर्घतः पातितः। अस्तु, एवम् अत्र प्रथमं यस्य श्लोकस्य सन्धिविच्छेदः कृतः अस्ति। इदानीं वयं किञ्चिदिव तेषां विभक्तिवचनविषयेऽपि चिन्तनं कुर्मः, अस्तु वा? इदानीम् अत्र गिरः इति मया उक्तं, तदहमपि न जानामि इति चिन्तयन्तु। अहं जानामि यद्यपि, इदानीम् अहमपि न जानामि इति चिन्तयन्तु, तत् त्यजामः। द्वितीयः शिष्यप्रदेयागमा इति यत्र वर्तते किल, तत्र तत्रापि त्यजामः। विख्याताः इति रूपस्य इति शब्दस्य रूपं किम्? कोऽपि वा वदति वा? कापि प्रथमा बहुवचनमस्ति महोदय। प्रथमा बहुवचनं, सम्यगेव। कवयः इति तत्र भवति, चिन्ता मास्तु। वसन्ति शब्दस्य रूपं किम्? बहुवचनं लट् लकारः, लट्लकार प्रथमपुरुष बहुवचनं, सम्यगेव भवत्या यदुक्तं तत् सम्यक्। इदानीं प्रश्नः अस्ति, इदानीं वसन्ति शब्दस्य लट्लकाररूपं यः कोऽपि वा पूर्णतया वक्तुमर्हति वा? वसति वसतः वसन्ति, अग्रे वससि वसतः वसथा, अग्रे वसामः वसामः। सम्यक्। इदानीं यः कोऽपि वा अस्य लोट्लकारं वक्तुमर्हति वा? लोट्लकारं कोऽपि वदति वा? गतकक्षायाम् अहम् उक्तं, भाग्यश्री भगिन्याः इदं निषेधः। मास्तु, मा निषेधः। अग्रे सुब्रह्मण्य महोदय वदति। वसिष्यति। नैव, अहं लोट् लकारं वदन् अस्मि, लृट्लकारः न, लोट्
लोट् हा वसतु हा वसतु वसतु वसतां वसन्तु अस्तु वसतं वसत आम् वसानि वसाव वसाम समीचीनम् अत्यन्तं समीचीनम् इदानीम् अपरः कश्चन इदानीं सुब्रह्मण्यमहोदयः मास्तु निषेधः अपरः कश्चन काचिद्वा लङ्लकारे किं भवति इति वक्तुमर्हति वा अवसत् आम्। अवसताम् अवसन् सम्यक् अवसः अवसतम् अवसत अवसतम् अवसताव अवसताम सम्यक् अत्यन्तं समीचीनम् एवं वयं सर्वेषामपि क्रियापदानाम् एवमेव किञ्चित् अभ्यासं कुर्मश्चेत् अरे महोदय भवान् दृट्लकारं त्यक्तवान् चिन्ता मास्तु पुनः कदाचित् पश्यामः इदानीं यत् सुलभमस्ति तद् अवगच्छामः एवं प्रत्येकस्यापि शब्दस्य अथवा धातोः प्रथमं लकारपञ्चके पञ्चकेन इदानीं लकारचतुष्टये प्रयत्नं कुर्मः नो चेत् लकारद्वये प्रयत्नं कुर्मः लकारत्रये प्रयत्नं कुर्मः लकारचतुष्टये प्रयत्नं कुर्मः न भविष्यति चेत् त्यजतु चिन्ता मास्तु पुनः अग्रे कदाचित् कर्तुं शक्यते इदानीम् अग्रिमः विषये एतावत्पर्यन्तं ये उक्तवन्तः तेषां कृते अवकाशः इदानीं नास्ति अन्येषां कृते नूतनजनेभ्यः एव अवकाशः पुनः अत्र इदानीं प्रश्नः अग्रिमः विषये इत्यस्य रूपं किम् विषये इत्यस्य आत्मनेपदी आत्मनेपदी नास्ति तद् क्रियापदं न तद् शब्दः क्रियापदं न सः नाम तद् नामपदमस्ति विषयः आम् रामे एकः कोऽपि एकः एव हा वदति नारायण महोदय पाण्डुरङ्गमहोदयः वदति वदतु महोदय अल विषयः आम् विषये शब्दः तस्य रूपं किं तस्य विभक्ति रूपं किं भवति सप्तमी विभक्ति सप्तमी एकवचनं एकवचनं सम्यक् पाण्डुरङ्गमहोदयस्यापि इदानीं बहिष्कारः अग्रिमः प्रश्नः यस्य रूपं किम् यस्य षष्ठी विभक्ति वर्तमान पाण्डुरङ्गमहोदयः मास्तु अग्रिमः कोऽपि अग्रिमः यस्य रूपं किं शीघ्रं नो चेत् अहमेव वदिष्यामि षष्ठीविभक्तिः एकवचनं सम्यक् अग्रिमः प्रभोः निर्धनाः भवति तज्जाड्यं तद् न जानीमः त्यजतु वसुधाधिपस्य रूपं किम् षष्ठी विभक्ति आम् एकवचनं सम्यक् सम्यक् कवयो ह्यर्थं विनापीश्वराः तस्य रूपं विनापीश्वराः इत्यत्र ईश्वराः शब्दः अस्ति तस्य रूपं किम् प्रथमा विभक्ति बहुवचनं नूतनेभ्यः केवलम् अवकाशः अस्तु कुत्स्याः स्युः कुपरीक्षकाः नमनयो यैरर्घतः पातिताः इति शब्दः अस्ति तद् पुनः चिन्तयामः अत्र कश्चन शब्दः अस्ति नूतनः शब्दः स्युः इति शब्दः अस्ति कः तत्र तद् शब्दः कीदृशः अस्ति सः इति प्रश्ने सति उत्तरमेव भवति अत्र वयं किञ्चिदिव प्रयत्नं कुर्मः आम् दृश्यते किल
आं महोदय। टङ्कनं न शक्यते। किमर्थं? कापि समस्या अस्ति वा? एकं क्षणम्। एकं क्षणम्। आम्, गच्छेत् इति तत्र विधिलिङ्गलकारः इति एकः अस्ति। वयं जानीमः कति लकाराः नाम 10 लकाराः। ते के इत्यत्र लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ् इति। तत्र लेट् इति लकारः तद् तस्य कृते वयं सर्वेपि लेट् स्मः, आङ्ग्लभाषायाः लेट् इत्यत्र तद् केवलं वेदे एव प्रयुज्यते। तस्य प्रयोगः उपयोगः केवलं वेदे मात्रं, वेदमात्रम् इति कारणेन तस्य परित्यागः तदस्माकम् अभ्यासे नास्ति। तथापि 10 लकाराः सन्ति। किमर्थम् इत्युक्ते लिङ्लकारे द्वौ भ्रातरौ स्तः। लिङ् इति पिता, तस्य पितुः द्वौ पुत्रौ। प्रथमस्य नाम विधिलिङ् इति, द्वितीयस्य नाम आशीलिङ् इति। अतः तथापि यद्यपि लेट् लकारः न उपयुज्यते चेदपि अस्मभ्यं 10 लकाराः सन्ति एव। ते के नाम लट् लिट् लुट् लृट्, लेट् नास्ति, लोट् लङ् विधिलिङ् आशीर्लिङ् लुङ् तथा लृङ् इति भवति। इदानीं विधिलिङ् रूपाणि किं कथं भवति नाम गच्छेत्, गच्छेताम्, गच्छेयुः, गच्छेः, गच्छेतं, गच्छेत, गच्छेयं, गच्छेव, गच्छेम इति भवन्ति रूपाणि। ओ बहु कष्टमस्ति भोः इति कथयन्ति चेत् तस्य कृते पुनः अवकाशः अस्ति। किञ्चिदिव चिन्तयन्तु। वयमिदानीं लङ्लकारं किञ्चिदिव जानीमः। लङ्लकारं न, लङ्लकारमपि जानीमः, गुणसन्धिमपि जानीमः। ईत्, ईताम्, ईयुः, ईः, ईतम्, अन्नभाषायां वदामः किल, ईत, इयम्, इव, इम। कथमस्य प्रयोगः, कथमत्र प्रयोगः इत्यत्र चिन्तयन्तु। पूर्वम् अस्माकम् अभ्यासः एवमासीत्। तीतः अन्तीसि तः थामीवहमः इति अत्र प्रयोगाः पूर्वमासन्। तीतः अन्ति इत्यत्र गच्छति गच्छतः गच्छन्ति इति आसीत्। अत्र अकारः युक्तः भवति, अडागमः भवति इति कारणेन अगच्छत्, अगच्छताम्, अगच्छन् इति रूपाणि आसन्। अत्र पुनः कथं भवति इत्यत्र पश्यन्तु। ईत् इति भवति। गच्छ, तस्य पुरतः अकारः इति विकरणप्रत्ययः कश्चन भवति, तदुत्तरम् ईत् इति भवति। गच्छ इत्यस्य अकारस्य गच्छ इति भवति, अकारस्य ईकारे ये भवति, गच्छेत् इति रूपं भवति। अग्रिमः तु विचारः इतोपि चिन्तयन्तु। अत्र किमस्ति, चरतम् इत्यस्ति। चरधातोः अत्र लेखनं कृतवन्तः वयम्। अतः अत्र चरतम् इत्यस्ति। अत्र चरतम् इत्यस्ति। तस्य किं भवति, चरन्तु, चरतु, चरतां, चरन्तु इति अस्ति। अत्र
गच्छेत् गच्छेतां गच्छेयुः इति भवति। महोदय भवान् चर इति उक्तवान्, गच्छ इति वदन् अस्ति इत्युक्ते व्यत्यासम् अवगच्छन्तु। भवन्तः भवत्सु कोऽपि अहं चरशब्दं वदिष्यामि, भवन्तः अहं गच्छतु शब्दं वदिष्यामि, सर्वेपि चर शब्दं वदन्तु कृपया। कोऽपि वा अन्म्यूट् करोतु। गच्छतु, गच्छतां, गच्छन्तु इति लकारे कृपया वदन्तु। चरेत्, चरेतां, चरेत चरेतां चरायुः चरेयुः, चरेयुः, चरायुः चरे चरे चरेः चरेतां चरेयुः, चरायुः न चरे, चरेयुः चरेयुः चरेत, चरेत चरेतां चरेयुः चरेयुः चरेः चरेत चरेतं चरेत चरेता चरेत, चरेता चरेयं चरेयं चरेवा चरेमा। सम्यक्। एवम् अत्र पश्यामश्चेत् एतयोर्मध्ये अधिक अन्तरं नास्ति इति। अत्र तु अस्ति, अत्र एत् भवति। अत्र अचरत् इत्यत्र पश्यन्ति चेत् तस्यापि रूपं समानमेव अस्ति, किञ्चिदिव व्यत्यासः तावदेव। अत्र अचरन् अस्ति, अत्र चरन्तु इत्यस्ति, अत्र चरेयुः इत्यस्ति, तावदेव व्यत्यासः। अत्र अचरः, अत्र चर इति गच्छेः, तावदेव। अचरतं गच्छेतम्, अचरत गच्छेत, चरतं चरत, गच्छेतं गच्छेत, तावदेव। अत्र अचरम् अस्ति, अत्र चराणि अस्ति, अत्र गच्छेयं, व्यत्यासं कृपया अवगच्छन्तु, जानन्तु च। अग्रिमः गच्छेव, अत्र अचराव, अत्र चराव, अत्र गच्छेव, वकारः समानः, अचराम चराम गच्छेम, तावदेव। एवम् अस्माभिः पञ्चलकाराः इदानीं ज्ञाताः इति मन्ये। वयं पञ्चलकारान् जानीमः इति अहं चिन्तयामि। अत्र पुनः स्युः इति शब्दः येषु कुत्र भवेत्? कोऽपि वदति वा? गच्छेयुः बहुवचने गच्छेयुः। तेन साकं गच्छति इति कारणेन तत् प्रथमपुरुषः बहुवचनं। धातुः कः भवति? असुभुवि धातु अस्ति इति शब्दः लट्लकारे यद्भवति तत् आसीत् इति लङ्लकारे भवति। अत्र भविष्यति इति शब्दः भिन्नः शब्दः भवति। अत्र अस्तु वयं जानीमः, देवताः आगत्य किं ददाति? वरं ददाति। सर्वेभ्यः अपि वरं ददाति, वधूभ्यः अपि वरेभ्यः अपि वरमेव ददाति सः। अतः अत्र पुनः चिन्तनीयं चेत् तत्र अस्य भवति स्यात् इति शब्दः भवति। स्यात् स्यातां स्युः इति विशिष्टः रूपः भवति। अतः अत्र कः शब्दः आसीत्? पूर्वम् अस्मभ्यं कुत्स्याः स्युः इति अत्र शब्दः कुपरीक्षकाः नमणयः इति अत्र विचारः वर्तते। अस्य श्लोकस्य विवरणं प्रायः अस्मिन् कक्षायां न भवेत् इति कारणेन किञ्चिदिव व्याकरणमेव अधिकं गच्छामः। वसन्ति इत्यस्य शब्दं यः कोऽपि वा विधिलिङ्लकारे वक्तुमर्हति वा? अत्र विद्यमानः कोऽपि वसति इति लट्लकारे अस्ति, तस्य महोदय आम् वसेत आम् वसेताम वसेयुः वसेत् वसेतां वसेयुः। सम्यक्। अग्रे वसेः वसेतम् आम् वसेत सम्यक्। वसेयं वसेव वसेम। सम्यक्, अत्यन्तम् अद्भुतम्। अस्तु वा, इदानीम् अत्र विचारं कुर्मश्चेत् श्लोकस्य किञ्चिदिव कुर्मः, नो चेत् गणेशमहोदयः निन्दति माम्। अतः शास्त्र उपस्कृत नाम शास्त्रमेव, उपस्कृतो नाम अलङ्कृतः इत्यर्थः। शास्त्रस्य अलङ्कारः यस्य वर्तते, यस्य अस्ति,
शब्द सुंदर गिरः गिरः नाम संस्कृतभाषायां गीः इत्यस्य अर्थः वाणी वाक् इत्यर्थः गिरः गीः गिरौ गिरः शास्त्रेण अलंकृत शब्द सुंदर गिरः इत्युक्ते अत्र तत्रैव दत्तः कवयः इति अधः दत्तः अस्ति शिष्यप्रदेयागमाः शिष्येभ्यः दातुं सर्वदा सिद्धाः ते कवयः विख्याताः पुनः अत्र श्लोकः सुलभतया नास्ति इति कारणेन किञ्चिदिव व्यत्यासं कुर्मः अत एव मया सर्वेषामपि शब्दानाम् अभ्यासः कारितः अस्य श्लोकस्य आरम्भः एवं भवति यस्य प्रभोः यस्य इत्यत्र पूर्वम् उक्तवान् अस्मि यावन याव प्रभोः इत्यत्र तत्र उकारान्तस्य षष्ठीविभक्तिरूपम् अस्ति किञ्चिदिव पुनः व्याकरणं प्रति प्रविशामश्चेत् सर्वेषां कृते अकारान्त रामशब्दः बहु सुलभः भवति परन्तु इकारान्त उकारान्तं प्रविशामश्चेत् बहु कष्टम् अनुभवन्ति कुतः इत्युक्ते तस्य उत्तरं नास्ति अत्र किञ्चित् पश्यन्तु कविः कविं कविना कवये कवेः कवौ इति सप्तसु विभक्तिषु कविशब्दस्य प्रयोगः एतेन साकम् अस्माभिः गुरुशब्दस्यापि अभ्यासः शक्यते तत् साकमेव तेन साकमेव एतेन साकमेव अत्र इकारः अस्ति इकारस्य स्थाने गुरुशब्दे ऋकारः भवति गुरुः द्वितीयाविभक्तौ किं भवति इत्यत्र अस्तु गुरुः मास्तु भानुः इति भवतु सुलभः भवति इति कारणेन स्वीकृतः चिन्ता मास्तु द्वितीयाविभक्तिः एवमेव भानुं कविम् अस्ति अत्र भानुम् अत्र कविना इत्यत्र भवति भानुना तावदेव व्यत्यासः अधिकः नास्ति एव चतुर्थीविभक्तौ किञ्चिदिव व्यत्यासः भवति कविः कवये भवति चेत् यकार इकारः यकारः भवति उकारः वकारः भवति तावदेव पश्यन्तु गु र वे तावदेव अधिकः व्यत्यासः नास्ति तर्हि अत्र किं भवति कोऽपि अन्मिट् कृत्वा वदति वा पश्यन्तु इकारः एकारं भवति एकारः भवति उकारः किं भवति भानवे किं भवति कवये भानवे भानवे इति भवति परन्तु भवान् गुरवे इति लिखितवान् किल इत्युक्ते अत्र भानवे इति भवति सम्यक् तत्र सन्देहः नास्ति परन्तु पञ्चमी विभक्तिः किं भवति भानवेः नैव अत्र इकारस्य एकारः उकारस्य किं भवति ओकारः भवति किल भानोः भानोः तर्हि षष्ठीविभक्तिः का भवति किं भवति रूपं सेम् भानोः भानोः कापी पेस्ट् अन्तिमं किं भवति सप्तमी विभक्तौ किं भवति भानेषु नैव कवौ भानौः भानौ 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 अस्तु अत्र पश्यन्तु कविः इत्यस्ति अत्र भानुः अस्ति अत्र इकारः अत्र उकारः अत्र कविम् अत्र भानुम् अत्र कविना अत्र भानुना अत्र कवये अत्र भानवे किमर्थम् अत्र गुरवे इति लिखितवान् अहम् इत्युक्ते गुरवे नमः गुरुवे नमः न गुरुवे नमः नास्ति सः प्रयोगः प्रयोगः किमस्ति
तस्मै श्री गुरवे नमः। तस्मै श्री गुरुवे नमः इति न। अतएव मया दोषः कृतः इति केचन चिन्तयेयुः। चिन्ता नास्ति मम। गुरवे इत्यस्य लेखनस्य उद्देशः आसीत् चतुर्थी विभक्तौ तद् गुरुवे नमः इति न भवति, गुरवे नमः इत्येव भवति। पंचमे विभक्तिः कवेः भानोः, अत्र ये तत्र वो, पुनः कवेः भानोः, कवौ भानौ इति रूपाणि भवन्ति। किञ्चिदिव उक्त्वा अग्रे विरमामः अद्य। अत्र कविः इति शब्दः अस्ति, द्विवचने किं भवति नामस्य कवि इति भवति। ई भानुः इत्यस्य किं भवितुमर्हति? भानु इति भवति, तावदेव, अधिकः नास्ति व्यत्यासः। तर्हि अत्र किं भवति? अत्रापि तदेव, इत्युक्ते भानु इत्येव भवति। भानुः भानु। अत्र किं भवति? कोऽपि वा अन्म्यूट् कृत्वा वक्तुमर्हति? भानुभ्याम् तावदेव। तत्र यथा रामाभ्याम् इत्यस्ति, अत्रापि कविभ्यां भानुभ्याम्। तर्हि अत्र किं भवति? अत्र किं भवति? कविभ्यां कविभ्यां पेस्ट् भानुभ्यां कविभ्याम्। अत्रापि तदेव प्रायः कापी पेस्ट्। सुलभमस्ति वा कष्टमस्ति वा? नैव। अत्र किं भवति? भानुभ्याम्। अत्रापि भानुभ्याम् इत्येव भवति। अत्र कवेः कवयोः भान्वोः कव्योः भान्वोः इति रूपं भवति। तदग्रे पश्यामः। 20 अभूत्। अग्रिमकक्षायां पुनः बहुवचनं। क्षम्यतां महोदय, तृतीया विभक्ति कविभिः अस्ति आगत्य वा? कविभिः तृतीया विभक्तिः इति बहुवचनं भवति। यदा वयं बहुवचनं गच्छामः तदा वदामः। अद्य केवलं द्विवचनमेव। अस्तु। कविभिः इति अग्रे भविष्यति। तद् कथमिति पुनः पश्यामः अग्रिमकक्षायां, गुरुवासरे इत्युक्ते गुरुवासरे। अस्तु, कोऽपि अत्र सन्देहः अस्ति वा कस्यापि? सन्देहः अस्ति चेत् पृच्छन्तु, नो चेत् विरमामः। सन्देहाः सन्ति चेत् इदानीमेव प्रष्टुं शक्नुवन्ति, नो चेत् समूहे अपि प्रायशः पृच्छन्ति चेत्। स्थापितुं आम्। परम्